तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मनः छित्त्वैनं संशयं योगम् आतिष्ठोतिष्ठ भारत। तस्मादज्ञानसम्भूतं तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मनः हृत्स्थं ज्ञानासिनात्मनः छित्त्वैनं संशयं योगम् छित्त्वैनं संशयं योगम् आतिष्ठोतिष्ठ भारत। आतिष्ठोतिष्ठ भारत। तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मनः तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मनः छित्त्वैनं संशयं योगम् आतिष्ठोतिष्ठ भारत। छित्त्वैनं संशयं योगम् आतिष्ठोतिष्ठ भारत। तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मनः छित्त्वैनं संशयं योगम् आतिष्ठोतिष्ठ भारत। ಶ್ಲೋಕಾರ್ಥ. ಎಲೈ ಭರತ ವಂಶೋತ್ತಮನೇ, ಆದ್ದರಿಂದ ಅಜ್ಞಾನದಿಂದ ಹುಟ್ಟಿದ ಹೃದಯದಲ್ಲಿ ಅಡಗಿರುವ ಆತ್ಮವಿಷಯಕವಾದ ಸಂಶಯವನ್ನು ಜ್ಞಾನವೆಂಬ ಕತ್ತಿಯಿಂದ ಕತ್ತರಿಸಿ ಜ್ಞಾನದಲ್ಲಿಯೇ ಆಶ್ರಯವನ್ನು ಪಡೆ, ಕಾರ್ಯೋನ್ಮುಖನಾಗು. ಓಂ ತತ್ಸದಿತಿ ಶ್ರೀಮದ್ಭಗವದ್ಗೀತಾಸು ಉಪನಿಷತ್ಸು ಬ್ರಹ್ಮವಿದ್ಯಾಯಾಂ ಯೋಗಶಾಸ್ತ್ರೇ ಶ್ರೀಕೃಷ್ಣಾರ್ಜುನ ಸಂವಾದೆ ಜ್ಞಾನಕರ್ಮಸನ್ಯಾಸಯೋಗೋ ನಾಮ ಚತುರ್ಥೋಧ್ಯಾಯಃ. ಹರಿಃ ಓಂ.